मानो वीरान् रुद्रभामिनो विधिरविष्मं दस्तदमित्वा हवामहे नमो हिरं जवाहवेसेनाम्ये दशाञ्जपदाय नमो नमः व्याधिनेणाम्पदाय नमः नमक्तुगवाय हिङ्गणे ज्ञानानाम्पदाय नमो नमः रुजर्वे परजदाय नमः नमो वञ्जादेवरुञ्जादेवदायूनाम्पदाय नमो नमः ऋषिङ्गेणायुषोद्गामसुगायिभ्यो जगागं सद्भ्योमुत्पदाम्पदाय नमो नमः शिवभ्यो नग्दञ्जलभ्यो वृन्दानाम्पदाय नमः नमः विघ्नेशने गृजराय गुणञ्जानाम्पदाय नमभ्यश्च भो नमो नमस्तुभ्यो जाग्रद्भ्यश्च भो नमः नमस्तयानेभ्यः सेनेभ्यश्च भो नमो नमस्तेभ्यो दापद्भ्यश्च भो नमः नमस्तवाभ्यश्च सवापादिभ्यश्च भो नमो नमः अश्वेभ्यो स्वापदिभ्यश्च भो नमः नमः व्याधिनेभ्यो विद्यं देभ्यश्च भो नमो गाणाभ्यस्त्रगं हरेभ्यश्च भो नमः नक्षत्रभ्यस्त्रङ्गहेतृभ्यश्च भो नमो महद्भ्योर्भगेभ्यश्च भो नमः नमस्तक्षभ्यर्धकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च भो नमः नमो राधेभ्यः पुञ्जिष्टेभ्यश्च भो नमो नमः